अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति। अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति। अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति। Pháp cú câu 38. Ai tâm không an trú, không biết chân diệu pháp, tịnh tín bị rúng động, trí tuệ không viên thành. अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति। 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 अनवठितचित्तस्य
सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य
चित्तस्य सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति अनवठितचित्तस्य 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 सद्धम्मं अविजानतो परिप्लवप्रसादस्य पय्यान् परिपूरति. Pháp cú câu 38. Ai tâm không an trú, không biết chân diệu pháp, tịnh tín bị rúng động, trí tuệ không viên thành.